अथर्ग्वेदे द्वितीयाष्टके द्वितीयोऽध्यायः। ॐ सुषुमाया तमद्रिभिर्गोश्रीतामत्सरा इमे सोमत्सरा इमे आराजानादिविस्पृशास्मत्रागन्तमुपनः इमे वामित्रावरुणागवाशिरः सोमाः शुक्रागवाशिरः इम आयातमिन्दवः सोमाः सोदध्याशिरः सुता सोदध्याशिरः उत वामुषसो बुधिसाकम् सूर्यस्य रश्मिभिः सुतो मित्राय वरुणाय पीतये चारुरृताय पीतये ताम् वान्धेनुन्नवासरीमम् शुन्दुहन्त्यद्रिभिः सोमम् दुहन्त्यद्रिभिः अस्मत्रागन्तमुपनोर्वाञ्चा सोमपीतये अयम् वामित्रावरुणाद्रिभिः सुतः सोम आपीतये सुतः प्रप्रपूष्णस्तु विजातस्य शस्यते महित्वमस्य तपसो न तन्दते स्तोत्रमस्य न तन्दते अर्चामि सुम्नयन्नहमन्त्यूतिम् मयो भुवम् विश्वस्य यो मन आयुयुवे मखो देव आयुयुवे मखः प्रहित्वा पूषन्नधिरन्नयामनिस्तोमेभिः कृण्वर्णवो यथा मृध उष्ट्रो न पीपरो मृधाः हुवेयत्वामयो भुवन् देवम् सख्याय मर्त्याः अस्माकमाङ्गूषान्द्युम्निनस्कृधि वाजेषु द्युम्निनस्कृधि यस्य ते पूषन्सख्ये विपन्यवः कृत्वा चित्सन्तो वसा बुभुज्रिर इति कृत्वा बुभुज्रिरे तामनुत्वा नवीयसीन्नियुतम् राजईमहे अहेळमान पुरुषम् ससरी भव वाजे वाजे सरी भव अस्या ऊषुण उपसातये भुवो हेळमानोररिवाङ् अजाश्वश्रवस्य तामजाश्व ओषुत्वा मवृतीमहि स्तोमेभिर्दस्म साधुभिः न हित्वा पूषन्नतिमन्य आघृणेन ते सख्यमपन्हुवे अस्तु श्रौषट्पुरो अग्निम् धिया दधानुतच्छर्धो दिव्यम् वृणीमः इन्द्रवायु वृणीमहे यद्धक्राणा विवस्वति नाभा सन्दायिनम् यसी अध प्रसून उपयन्तु धीतयो देवाङ्गच्छानधीतयाः यद्धत्यन्मित्रावरुणावृता दद्या ददाथे अनृतम् स्वेन मन्युना दक्षस्य स्वेन मन्युना युवोरित्थाधिसद्मस्वपश्याम हिरण्ययम् देभिश्च न मनसा स्वेभिरक्षभिः सोमस्य स्वेभिरक्षभिः युवाम् स्तोमेभिर्देवयन्तो अश्विनाः श्रावयन्त इव श्लोकमायवो युवाम् भव्याभ्या आयवाः युवो